हरिणीं सुवर्णर तत्र चाम् चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीं यस्यां हिरण्यं प्रभूतम् इन्द्रियं कामश्चं गुरुराणां महालक्ष्मी च विद्महे तन्नो लक्ष्मी प्रचोदयात् वो देवताभ्यो नमः कर्पूरनीराञ्जनं दर्शयामि ते ब्रह्मा गले विष्णुः मुखे रुद्रप्रतिष्ठितः मध्ये देवगणाः सर्वे रोमगूपे महर्षयः नागाः पुच्छे मुनाग्रेषु एचाष्टौ कुलपर्वताः मूत्रे गङ्गादयो नद्यो नेत्रयो शशिभास्करो एते यस्या सनुवरदास्तु मे समस्तगोदेवताः प्रीयताम् नूनाधिकं सर्वं दुःखनमस्तु। आज भी